नमामि शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिं लोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरणं नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि कारुण्यकरं भवस्यमहङ्करं वापि सदा नमामि दातारं दीप्सितानमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातितं नमामि